नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं निरुक्तोक्तदेवतायाः विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। निरुक्तदृष्ट्या कति प्रकारकाः देवताः सन्ति? त्रयप्रकारकाः देवताः काः भवन्ति? पृथिवीस्थानीया, अंतरिक्षस्थानीया, द्युस्थानीया इति। सूर्यः कस्य स्थानस्य देवता भवति? द्युस्थानस्य। वायु, वृष्टि, विद्युतः कस्य स्थानस्य देवताः भवन्ति? अंतरिक्षस्थानस्य। पृथिवी वरुणौ कस्य स्थानस्य देवौ भवतः? भूस्थानस्य। तल्लज्जाः देवताः काः भवन्ति? सूर्याग्निवायवः। सूर्याग्निवायवः किमर्थं तल्लज्जाः देवताः भवन्ति? पुरुषायितकर्मणि प्रवृत्तत्वात्। काः देवताः द्वन्द्वीकृत्य स्तुवन्ति? मित्र, वरुण, अग्नि, उषा, सोमाः। अग्निर्ज्वाला का भवति? सूर्यस्य जिह्वा। सूर्यस्य किरणाः कीदृशाः भवन्ति? हस्तसदृशाः। सूर्यस्य मण्डलं किं भवति? चक्षुः। ऋग्वेदे देवतानां संख्याः कति निर्दिष्टाः सन्ति? 33 प्रधानाः देवताः कति भवन्ति? 20 देवताः। प्रधानतमाः देवताः काः भवन्ति? इन्द्राग्निसोमाः। ऋग्वेदे इन्द्रवत् कौ द्वौ देवौ न स्तूयेते? रुद्रविष्णु। ऋग्वेदीय रुद्रः कीदृशः भवति? अन्तकः अथवा प्रलयकर्ता। विष्णुः जगत्पालनकर्ता इति कस्मिन् वेदे अयं विषयः उल्लिखितः अस्ति? ऋग्वेदे। ऋग्वेदीय देवताः कति भागेन विभक्ताः सन्ति? भागत्रयेण। ऋग्वेदीय देवतानां यः विभागः कृतः स विभागः कः? स्वर्गस्थाः, आकाशस्थाः, भूमिष्ठाः इति। ऋग्वेदस्य आदित्याः कस्य स्थानस्य देवाः भवति? स्वर्गस्थानीयाः अथवा स्वर्गस्थानीयस्य। ऋग्वेददृष्ट्या मेघविद्युतादयः कस्य स्थानस्य
देवताः भवन्ति आकाशस्थानस्य देवताः भवन्ति अग्न्यादयः कस्य स्थानस्य देवताः भवन्ति पृथिवीस्थानस्य के देवाः स्वानुकूलाः भवन्ति उपकारिणदेवाः उपकारिणदेवताः के भवन्ति निर्जलमेघादयः आद्याः देवाः के भवन्ति अग्नि उषा सूर्याः इति प्राकृतिकदेवताः काः भवन्ति अग्नि उषा सूर्याः अग्नि उषा सूर्याः किमर्थं प्राकृतिकदेवताः भवन्ति प्रकाशक अंधकार निवर्तक गुणयुक्तत्वात् अनेके देवता ग्रंथाः आसन् परम् इदानीं कः देवता ग्रंथाः उपलभ्यते बृहद्देवता साक्ष्य देवता इति सूत्रं कुत्र अस्ति सिद्धान्तकौमुद्याः बिवृतौ देवतानां कति लक्षणानि उक्तानि सन्ति द्वे लक्षणे उक्ते स्तः अद्य एतावत् पर्यन्तम् निरुक्तोक्तदेवतानां प्रथमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः द्वितीयभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।